ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद् भगवद् गीता, श्रीमद् भगवद् गीता अष्टादशोऽध्यायः, अष्टादशोऽध्यायः मोक्षसन्न्यासयोगः, मोक्षसन्न्यासयोगः। संजय उवाच, संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः, पार्थस्य च महात्मनः संवादमिममश्रौषम्, संवादमिममश्रौषम् अद्भुतं रोमहर्षणम्, अद्भुतं रोमहर्षणम् इत्यहं वासुदेवस्य पार्थस्य च महात्मनः, इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषमद्भुतं रोमहर्षणम्, संवादमिममश्रौषमद्भुतं रोमहर्षणम् इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषमद्भुतं रोमहर्षणम् इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषमद्भुतं रोमहर्षणम् व्यासप्रसादाच्छ्रुतवान्, एतद्गुह्यमहं परम्, एतद्गुह्यमहं परम् योगै योगेश्वरात् कृष्णात्, योगै योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्, साक्षात् कथयत स्वयम् व्यास प्रसादाच्छ्रुतवानेतद्गुह्यमहं परम्, व्यासप्रसादाच्छ्रुतवानेतद्गुह्यमहं परम् योगै योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम्, योगै योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम् व्यास प्रसादाच्छ्रुतवानेतद्गुह्यमहं परम् योगै योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम् व्यासप्रसादाच्छ्रुतवानेतद्गुह्यमहं परम् योगै योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयम् राजन् संस्मृत्य संस्मृत्य, राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम्, संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम्, केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः, हृष्यामि च मुहुर्मुहुः राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम्, राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः, केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः, राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य, तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः, रूपमत्यद्भुतं हरेः
विस्मयो मे महान् राजन् विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः हृष्यामि च पुनः पुनः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम ध्रुवानीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः हरिः ॐ तत्सत् हरिः ॐ तत्सत्